व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः चलति। अद्य अन्तोदात्तादुत्तरपदादन्यतरस्यामनित्यसमासे उडिदं पदाद्यपुंरैद्युभ्यः अष्टनो दीर्घात् शतुरनुमो नद्यजाति एतेषां सूत्राणां विचारः अत्र भविष्यति। पूर्वदिने अन्तोदात्तादुत्पदादन्यतरस्यामनित्यसमासे इति सूत्रस्य यः काशिकायां विचारः वर्तते तस्य विवेचनं जातमासीत्। अद्य महाभाष्यस्यैव विचारः यः अवशिष्टः वर्तते तद्विषये किञ्चिदुच्यते। अत्र अन्तोदात्तादुत्तरपदादन्यतरस्यामनित्यसमासे इति सूत्रे अत्र प्रथमः एव प्रश्नः भाष्यकारेण उत्थापितः, उत्तरपदग्रहणं किमर्थम् इति। अत्र इति प्रश्नस्य उपरि किञ्चित् विचारयति तावत् कैयटः। सः कथयति अनित्यसमासे इत्याधारसप्तमी इत्यास्यते। आधारसप्तमी इत्यस्य किं तात्पर्यम्? यतोहि सर्वा सप्तमी आधारसप्तमी एव भवति। इयम् आधारसप्तमी वर्तते, एतस्य किं तात्पर्यं भवति? वस्तुतः एतस्य तात्पर्यम् इदमेव अस्ति, यत्र एषा या सप्तमी वर्तते सा उपपदविभक्तित्वेन नाङ्गीकृता, अपि तु सप्तम्यधिकरणे इति सूत्रेण या सप्तमी भवति सा एव सप्तमी अत्र विद्यते इत्यस्य तात्पर्यमस्ति। तो अनित्यसमासे इत्यत्र आधारसमस्य अर्थात् अनित्यसमासस्य अन्तोदात्तात् एकाचः परा या तृतीयाद्विभक्तिः सा विकल्पेन उदात्ता भवति इति सूत्रार्थः अत्र आश्रीयते। तेन उत्तरपदग्रहणस्य आवश्यकता एव नास्ति। अनित्यसमासस्य यः अन्तोदात्त एकाच वर्तते तस्मात् परा या तृतीयादिर्विभक्तिः टा प्रभृतयः याः विभक्तयः सन्ति ताः विकल्पेन उदात्ताः भवन्ति। अनेन तत्र अर्थ स्वीकारेणैव कार्यं स्यात्। अत्र उत्तरपदग्रहणस्य आवश्यकता नास्ति इति धिया उत्तरपदग्रहणं किमर्थम् इति भाष्यकारस्य प्रश्नः वर्तते। अत्र उत्तरपदस्य प्रयोजनं प्रदर्शयन् भाष्यकारः कथयति अथ एकाच्ग्रहणम् उत्तरपदविशेषणं विज्ञायेत एकाच् यदुत्तरपदं तस्मात् एवं रूपेण व्याख्यानं करोति। अर्थात् उत्तरपदग्रहणम् अत्र उत्तरपदविशेषणं भवति। अर्थात् उत्तरपदात् एकाच उत्तरपदात् एवं
अत्र एतस्य ग्रहणं करणीयम्। तदा उच्यते अथ अक्रियमाणे उत्तरपदग्रहणे कस्य एकाच ग्रहणं विशेषणं स्यात्। यदा उत्तरपदस्य ग्रहणं न स्यात् तर्हि एकाच इति यद् वर्तते तर्हि कस्य विशेषणं स्यात्। तदा उच्यते उत्तरपदाभावे समासस्य विशेषणं स्यात्। समासग्रहणं समासविशेषणम् इति भाष्यकारः कथयति। तदा पुनः भाष्यकारः समादधाति अस्ति चेदानीं कश्चित् एकाच समासः। यदा समासग्रहणस्य समासस्य एकाच इति विशेषणं स्यात् तर्हि एवं भूतः कः समासः यः एकाच भवेत्। यदर्थम् एकाच ग्रहणं भवता क्रियते तदा उच्यते अस्ति इत्याह। यदा अत्र शुनः ऊर्क श्वोर्क श्व ऊर्ज सोर्ज अत्र सोर्क इति अत्र एकाच समासः। तस्य अत्र उदात्तता स्यात्। एवं अत्र दत्तं वर्तते। एतद्विषये कैयटः कथयति समासविशेषणमिति अनित्यसमासे इति सत्सप्तमी विज्ञायते। अत्र आधारः सत्सप्तमी वर्तते। ततश्च समासश्रुतत्वात् तस्य एकाच ग्रहणम् अन्तोदात्तं विशेषणं विज्ञायते न तु अश्रुतस्य उत्तरपदस्य। एवं अर्थात अनित्य समासे सति एवं रूपेण तत्र अर्थः श्रूयते। न तु अनित्य समास विषये या अनित्य समास तत्र अनित्य समासस्य एवं विषय एवं तत्र सत् सत्यम् एवं तत् विषय सत्य न ग्रहणीय एवं तात्पर्यं वर्तते। तर्हि अनया रीत्या अत्र किं स्यात् यदा उत्तरपदग्रहणं न क्रियते तदा यथा पूर्वम् उक्तम् अत्र उत्तरपदग्रहणाभावे समासस्य विशेषणं स्यात्। यद् भाष्यकारः उक्तवान् अस्ति कश्चन एवं भूतः समासः यत्र स्यात् तर्हि यत्र सोर्क इति अत्र प्रयोजनमपि दत्तं वर्तते। फलतः अत्र उत्तरपदग्रहणस्य आवश्यकता नास्ति। उत्तरपदग्रहणं विनैव अत्र कार्यं भवितुमर्हति। फलतः अत्र तादृशं स्वरूपं नाङ्गीकरणीयम् एवं रूपेण अत्र प्रपञ्चितम्। वस्तुतः अत्र केवलम् एकस्यैव प्रयोगस्य कृते सामान्यं सूत्रं नारभ्यते। अतः अत्र उत्तरपदग्रहणम् आवश्यकम्। तेन एकाज उत्तरपदम् एवं भूतः यः समासः तत्र अन्तोदात्तता भवेत्। एतदर्थम् अत्र एतत्सूत्रं प्रवर्तते। तेन अत्र परमवाचा परमवाची परमत्वचा परमत्वचि इत्यादि अपि भवति। एवं रूपेण अत्र स्वीकरणीयम्। इत्थम् एव सूचयितुं यद्यपि उत्तरपद तत्र समासः तत्र एकाच समासोऽपि भवितुमर्हति। एवं भूताः प्रयोगाः वर्तन्ते किन्तु तत्र एकं भूताः प्रयोगः अल्पाः इत्येव कृत्वा एतत् अत्र स्वीकरणीयम् इति भाष्यस्य मन्ये आशयः वर्तते। तद्धिया एतदुक्तं। किन्तु एवं नास्ति यत् एकाच इति समासस्यापि चेत् विशेषणं स्वीक्रियते तर्हि तस्यापि किञ्चित् उदाहरणं तु भवितुमर्हति। किन्तु सामान्यरूपेण बहूनि उदाहरणानि न भवितुमर्हन्ति इति कृत्वा एवं भूतः विचारः अत्र भगवता भाष्यकारेण कैयटेन उद्योतकारेण च विहितम्। अस्तु तावत्। अग्रे सूत्रं वर्तते ऊर्डिदं पदाद्यपुंरैद्युभ्यः
एतस्य सूत्रस्य विषये तावत् काशिकाकारः वदति ऊठ इदं पदादि अप पुम रई दिव एते ये शब्दाः वर्तन्ते। एतेभ्यः प्रातिपदिकेभ्यः असर्वनामस्थान विभक्तिः। असर्वनामस्थान विभक्ति इत्युक्ते शशादि विभक्ति किं भवति उदात्ता भवति। यथा पृष्ठव्हा इत्यत्र पृष्ठं भवति इति पृष्ठवाः शशि पृष्ठव्हा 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 अत्र ऊठ शब्दः वर्तते। ततः परा विभक्ति अत्र शस्य विभक्ति टा विभक्ति एषा विभक्ति अत्र उदात्ता भवति। एवमेव इदम् इत्यादि अपि बोध्यम्। इदम् इति विषयेपि तत्र अत्र ऊठ उपधा ग्रहणं कर्तव्यम्। ऊठ अत्र उपधा विषये स्यात् अन्ते न स्यात्। यथा अत्र पृष्ठवाः इत्यत्र वा घटकः यः वकारः वाः इत्यत्र यः वकारः तस्य स्थाने वाः ऊठ इति सूत्रेण ऊठ भवति। तेन अत्र ऊठ उपधायां तिष्ठति किन्तु अक्षर दिव इत्यत्र दिव इत्यस्य ऊठ भवति सः अन्ते वर्तते अतः तस्य ग्रहणम् अत्र न भवति। तेन अक्षर दिवा अक्षर दिवे इत्यत्र न जायते। इदम् इति शब्दस्य आभ्याम् एभिः इत्यत्र अत्र आभ्याम् एभिः इत्यभ्यां घटकस्य अत्र आकारस्य भिस् घटकस्य इकारस्य अत्र उदात्तता भवति। अन्तोदात्तात् इत्यधिकारात् अन्वादेशे न भवति। अथो आभ्यां निपुणाभ्याम् अधीतम् अत्र अन्वादेशे वर्तते अतः अत्र न भवति। पदादयः अर्थात् पदादि विषय पद्दन्नो मास इति पदादयः गृह्यन्ते। तो पद्दन्नो मास इत्येवादयः निश पर्यन्ताः इह गृह्यन्ते। निपदः चतुरो जहि या दतो धावते अत्र निपदः इत्यत्र दा घटकः अकारः यः वर्तते सः अत्र उदात्तः भवति अनेन सूत्रेण। एवं दतो धावते दतः इत्यत्र ता घटकः अकारः उदात्तः भवति। असन प्रभृतिभ्यो विभक्तिः अनुदात्तै भवति। तो पद दत् नो मास अत्र तु भवति किन्तु अतएव अत्र उक्तम् आसीत् पद्दन्नो मास इति निष्पर्यन्तः एव गृह्यन्ते। असन प्रभृतिभ्यः यह विभक्ति स अनुदात्तै भवति। ग्रीवायां बद्धः अपि क्व आसनि ग्रीवायां बद्धः अपि कक्ष आसनि आसन इत्यत्र तत्र अनुदात्तः भवति। मत्स्यं नदानम् उदनि क्षियन्तम् अत्र उदनि इत्यत्र इकारः अनुदात्तः एव भवति। अप इति शब्द विषये अपः पश्य अद्भिः अद्भ्यः अत्र अपः इति शस् विभक्तिः अत्र वर्तते। तद्घटकः यः अकारः सः उदात्तः भवति अनेन। अद्भिः इत्यत्र भिस् अद्भ्यः इत्यत्र भ्यस्। पुम् इत्यत्र पुंसा पुंभ्यां पुंभ्यः पुंसा पुंसे अत्रापि सर्वा अपि विभक्तिः उदात्तः भवति। रै इति रायः पश्य अत्र शस् विभक्ति राभ्यां राभिः इत्यत्र भ्यां भिस् इति। एवं दिवित शब्दाः दिवः पश्य अत्र शस् विभक्ति दिवा दिवे इत्यत्र टा विभक्ति ङे विभक्ति। एते सर्वेपि विभक्ति संज्ञकाः प्रत्ययाः सुप् प्रत्ययाः तत्र उदात्ताः भवन्ति अनेन सूत्रेण। तो एवं विचारः काशिकायाम् एतस्य सूत्रस्य विषये वर्तते। अधुना वयं भाष्यग्रन्थं पश्यामः। भाष्यकारः अत्र किं वदति? भाष्यकारः कथयति पदादिषु निष्पर्यन्तानि प्रयोजयन्ति अन्यानि पदादीनि उदात्त निवृत्तिस्वरेण सिद्धानि इति वदति। अर्थात अत्र यत् सूत्रं वर्तते
अत्र पदादि विषये यतोहि पदादि इत्यस्यैव तत्र ग्रहणं तेन रूपेण कृतं यत्र अनेकानि तत्र पदादि प्रातिपदिकानि वर्तन्ते यस्य पदादि येषां तत्र पदादि आदेशाः भवन्ति तद्विषये तस्य चिन्तनं जायते। अत्र भाष्यकारः वदति यत् तद्दन्नो मास हृन् निशन् न्यूषन् दोषन् न्यकन् न्यकन् अत्र न्यकन् छकन् नुदन् नुदन् इत्यत्र तु भवति आशन् इत्यादि न भवति। अतएव अत्र पदादिषु निष्पर्यन्तं क्षमतां तत्र पद्दन्नो मास हृन् निशन् निश निश इति यावत् क्षमतां पद दन पद्दन् नो मास हृन् निशन् निश इति असन नहीं असन इत्यादि से तो न भवति। तो एवं अन्यानि पदादीनि उदात्त निवृत्तिस्वरेण उदात्तानि भवन्ति उदात्त निवृत्तिस्वरेण एतानि तत्र उदात्तानि भवन्ति। अत्र कैयटः कथयति पद्दन्नो मास इति सूत्र निर्दिष्टाः पदादयः गृह्यन्ते एकादिग्रहणम् इह अनुवर्तते इति निशः परे अनेकाच्त्वात् न गृह्यन्ते। अत्र प्रश्नः कश्चन जायेत यत् यदा पदादिषु इति कथितं वर्तते पदाद्यपुम्रैद्युभ्य इत्यवरूपेण उक्तं वर्तते तो पदादि इत्यनेन सर्वेषां ग्रहणं कथं निष्पर्यन्तमेव गृहीताः स्युः ते शब्दाः असन् प्रभृताः कथं न गृहीताः स्युः इति प्रश्नः जायेत। तदा उच्यते अत्र सावेकाचस्तृतीयादिर्भक्तिः इत्यस्मात् सूत्रात् अत्र एकाचित्यस्य अनुवृत्तिर्भवति। तो यः एकाच पदादि तस्य ग्रहणं तु भवति यः अनेकाच पदादि तस्य ग्रहणं न भवति। तो निष्प्रभृतयः पदादयः एकाच वर्तन्ते अतः तेषां ग्रहणं भवति। आसन् प्रभृतयः द्व्यचकाः वर्तन्ते इति तेषां ग्रहणं न भवति इति रहस्यं वर्तते। एकाच ग्रहणं चिहि अनुवर्तयति निशा परे अनेकास्त्वा न गृह्यन्ते यदा तु अल्लोपे कृते एकाचः भवन्ति तदा उदात्त निवृत्तिस्वरेणते तेषां तत्र विभक्तिः उदात्ता भवत्येव। येऽपि आद्युदात्तानां स्थाने विधीयन्ते आदेशाः तेऽपि अन्तोदात्ताः निपात्यन्ते इति धिया अत्र भाष्यकारेण एवं भूतः विचारः कृतः वर्तते। अग्रे तावत् वार्तिकं वर्तते ऊठ्युपधा ग्रहणं करणीयम्। ऊठ विषये उपधा ग्रहणं करणीयम् अर्थात् ऊठ यदा उपधायां भवेत् तदैव तस्य ग्रहणं भवति अन्यथा न भवति। अर्थात् अन्ते भवति चेत् न भवति। अन्त्यप्रतिषेधार्थं किं प्रयोजनम् अन्त्यप्रतिषेधार्थम् अन्त्यः यत्र ऊठ भवति तस्य ग्रहणं न भवेत् इति कृत्वा ऊठि उपधा ग्रहणं कर्तव्यम् इति अत्र उक्तं वर्तते। अन्त्यस्य मा भूत् अक्षद्दिवा अक्षद्दिवेयो रूपेण उपधा रूपः ऊठ गृह्यते न तु अन्यः एतस्य मुख्यं तात्पर्यं वर्तते। तेन पृष्ठौघा विश्वौघा एतेषां तु ग्रहणं भवति अन्येषां न भवति इत्यर्थः। अग्रे तावत् अत्र सूत्रं वर्तते अष्टनो दीर्घात्। अष्टनो दीर्घात् इस सूत्रस्य व्याख्यानं तावत् काशिकाकारः वदति अष्टनो दीर्घात् असर्वनामस्थान विभक्तिः उदात्ता भवति। अष्टनो दीर्घान्तात् अष्टन शब्दात् दीर्घान्तात् अष्टन शब्दात् या असर्वनामस्थान विभक्ति अर्थात् शशादि विभक्ति स उदात्ता भवति। यथा अष्टाभिः अष्टाभ्यः अष्टासु अत्र दीर्घान्तः अष्ट शब्द वर्तते अष्टा इति वर्तते। तस्मात् अत्र
सशादि विभक्ति अर्थात भीष इत्यत्र अष्टाभ्यः अष्टासु अत्र भवति घृतादिषु पाठात् अष्टन शब्दः अन्तोदात्तः वर्तते घृतादीनां च इति सूत्रेण तत्र झल्युपोत्तमम् इत्येतस्य अपवादः विभक्तेः उदात्तत्वं विधीयते अर्थात इदं सूत्रं झल्युपोत्तमम् इति अपवादत्वात् प्रबाद्य विभक्तिम् उदात्तं विदधाति प्रश्नः भवति अत्र दीर्घात् इति किम् तो अष्टसु प्रक्रमेषु ब्राह्मणो अग्निन आदधीत जय श्री राम। यद्यपि अत्र ससादि विभक्तिः सुपवर्तते किन्तु दीर्घात् परः नास्ति केवलम् अष्टनः इत्येव सूत्रं स्यात् अष्टसु इत्यत्रापि सु अत्र उदात्तः स्यात् तेन इष्टस्य प्रयोगस्य असिद्धिः स्यात् इति कृत्वा अत्र दीर्घात् इति उक्तं वर्तते इदमेव दीर्घग्रहणम् अष्टनः आत्मविकल्पम् अपि ज्ञापयति कृतात्वस्य च षट्संज्ञां ज्ञापयति अन्यथा हि आत्मपक्षे सावकाशः अष्टनः स्वरः परत्वात् अनात्मपक्षे षट्स्वरेण बाधिष्यते इति किं दीर्घग्रहणेन इति विचारः अत्र काशिकाकारेण विहितः अधुना वयं भाष्यग्रन्थं पश्यामः भाष्यकारः अत्र एतद्विषये किं विचारयति भाष्यकारः कथयति स एव प्रश्नः अत्रापि वर्तते दीर्घग्रहणं किमर्थम् अष्टसु प्रक्रमेषु ब्राह्मण आदधीत दीर्घग्रहणं न स्यात् अष्टसु इति सु इत्यस्यापि उदात्तता भवेत् इति कृत्वा कृतं वर्तते चेते दीर्घात् इति शक्यम् अकर्तुम् अर्थात् दीर्घग्रहणस्य अत्र आवश्यकता नास्ति कस्मान्न भवति अष्टसु प्रक्रमेषु ब्राह्मण आदधीत इत्यत्र अष्टसु इति सु इत्यस्य अत्र उदात्तता कथं वार्यते उच्यते षट्स्वरोऽत्र बाधकः भविष्यति षट्स्वरः एतस्य बाधकः भविष्यति कथं अत्र बाधकः भविष्यति यतो हि न प्राप्ते षट्स्वरे अष्टनः स्वर आरभ्यते न प्राप्ते अर्थात अवश्य प्राप्त षट्स्वरस्य अवश्य प्राप्तो अष्टनः स्वरः आरभ्यते स यथैव दीर्घात् बाधते एवं ह्रस्वादपि बाधेत सामान्य बाध चिंता विषये तेन दीर्घस्यैव बाधकः स्यात् ह्रस्वस्य विषये बाधकः न स्यात् एतदर्थम् अत्र दीर्घग्रहणं करणीयम् न दीर्घात् षट्स्वरः प्राप्नोति दीर्घात् षट्स्वरः न प्राप्नोति किं कारण आत्वे कृते षट् संज्ञा भावः आत्वे कृते षट् संज्ञा न भवति अतः एवं अत्र कृतं वर्तते अतः उत्तरं पठति अष्टन अविभक्तो इति नित्यत्वात् आत्मविधे व्यभिचाराभावात् विकल्पेऽपि चात्वस्य ह्रस्वान्तात् परत्वात् षट्स्वरेणैव भाव्यम् इति विषयात्र प्रश्नः वर्तते तेन अस्मादेव दीर्घग्रहणात् अष्टानाविभक्तो इति सूत्रेण यत् आत्मं विधीयते तद् वैकल्पिकं सिद्ध्यति अग्रे तावत् वार्तिकं भवति अष्टनो दीर्घग्रहणं षट् संज्ञा ज्ञापकम् आकारान्तस्य नुडर्थम् इति अष्टनः दीर्घग्रहणं क्रियते किमर्थं क्रियते ज्ञापकार्थं क्रियते किं ज्ञाप्यम् एतत् ज्ञाप्यति आचार्यः भवति आत्वे कृते षट् संज्ञा आत्वे कृतेपि षट् संज्ञा भवति किन्तु प्रश्नः भवति किम् एतस्य ज्ञापने प्रयोजनं ज्ञापनस्य प्रयोजनं किं वर्तते आकारान्तस्य नुडर्थम् आकारान्तस्य नुडागम विधानार्थं तेन अष्टानाविति रूपं भवति आकारान्तस्य नुडागमः कथं स्यात् न किमपि सूत्रं वर्तते तत्र नुडागम विधायकं किन्तु यदा षट् संज्ञा भवति षट् चतुर्भ्यश्च इति सूत्रेण नुडागमः भवति तेन अष्टानामिति सिद्ध्यति षण्णामिति सिद्ध्यति एते सर्वे सिद्धाः भवन्ति तत्र उच्यते ननु च नित्यम् आत्मम् तर्हि स्यादेव एतदेव ज्ञापयति विभाषा आत्ममिति यदं दीर्घग्रहणं करोति
अनेन विभाषते इतर्था ही अष्टनः इत्येव ब्रूयात् अर्थात न चेत् दीर्घग्रहणं क्रियते तर्हि अष्टनः इत्येव सूत्रं स्यात् अष्टनो दीर्घात् इति सूत्रं न स्यात् एवं रीत्या एतस्य सूत्रस्य सम्यक्तया व्याख्यानं भगवता भाष्यकारेण कैयटादिना च विहितं वर्तते। अधुना वयं तत्र अपरं सूत्रं विचारयामः। शतुरनुमो नद्यजाति। शतुरनुमो नद्यजाति इस सूत्र विषये किं विचारयति तावत् काशिकाकारः सः कथयति यत् एतस्मिन् सूत्रे तावत् अन्तोदात्तादुत्तरपदादन्यतरस्यामनित्य समासे इत्यस्मात् सूत्रात् अन्तोदात्तात् इत्यस्य अत्र अनुवृत्तिर्भवति। तेन एतस्य सूत्रस्य अर्थः सम्पद्यते अनुम यः शत्रुप्रत्ययान्तः एवं भूतः शत्रुप्रत्ययान्तः वर्तते भवेत् यत्र नुमागमः न भवितुमर्हेत् तदन्तात् अन्तोदात्त तदन्तः यः अन्तोदात्तः शत्रुप्रत्ययान्तः शब्दः तस्मात् परा या नदी नदार्थात् नदी संज्ञा कहा। नदी संज्ञा कदा भवति यदा गीन् गीस् गीन् इति भवति तदा तो नदी अजादि ततः परा या अजादि विभक्ति असर्वनावस्थान रूपा अर्थात सर्वनावस्थान संज्ञका या अजादि विभक्ति सर्वनावस्थान भिन्न या अजादि विभक्ति सा उदात्ता भवति। यथा तुदति इति अत्र तुद व्यथने धातु तस्मात् शत्रु प्रत्ययः तुदत् इति भवति। स्त्रीत्व विवक्षायाम् अत्र ऋण्येभ्यो ङीप् अत्र नहीं क्षमताम् अत्र ऋण्येभ्यो ङीप् किम् अत्र उगितस्य इति सूत्रेण अत्र ङीप् भवति। तेन तुदति नुदति लुनति पुनति एवं रूपेण एते प्रयोगः वर्तन्ते। तुदति तावत् यः ईवृत्सा नदी संज्ञा तस्य भवति। अतः तस्मात् परा या शशादि विभक्ति सा उदात्ता भवति। अत्र तुदतिः नुदतिः लुनतिः पुनतिः इति भवति। अन्यत्र तुदता लुनता पुनता अत्र टा विभक्तिः वर्तते स उदात्ता भवति। अनुम इति किं तुदन्ति नुदन्ति अत्र नुम वर्तते अत्र न जायते। अत्रापि उपदेशादिति ल सार्वधातुकानुदात्तत्वे एकादेशः भवति तस्य एकादेश उदात्तोनुदात्तः इत्यनेन उदात्तता जायते। तस्य पूर्वत्र सिद्धं नेष्यते इति शत्रन्तम् अन्तोदात्तं भवति अनेन प्रतिपाद्यते काशिकाकारेण। नद्यजाति इत्यस्य कथनस्य का आवश्यकता वर्तते। शतुरन्वो नद्यजाति अजादि विभक्तिः असर्वनामस्थान उदात्ता भवति तस्य किं तात्पर्यं वर्तते। तदा उच्यते यदा नद्यजाति इति नोच्यते तर्हि तुदद्भ्यां नुदद्भ्यां तुदद्भि नुदद्भि अत्रापि स्यात्। अत्र अजादि विभक्तिर्नास्ति एतदर्थं तदुक्तं वर्तते। एवं अन्तोदात्तात् इत्येव तेन ददति ददति दधतः इति भवति। अभ्यस्तानामादि इत्यनेन आद्युदात्तौ ददति दधतः इति शब्दः अतः एतेषां ग्रहणम् अत्र न भवति। बृहन्महतो रूपसङ्ख्यानं बृहत् शब्दस्य महत् शब्दस्यापि अत्र तथा ग्रहणं भवति। तेन बृहति बृहतो महति महतो एवं रूपेण अत्र विचारः सञ्जातः। एतस्मिन् विषये भाष्य विषये वयं विचारयामः। भाष्यकारः किं वदति। भाष्यकारः अत्र बहु न विचार्यते, संक्षेपेण एव स्वीयं विचारं प्रस्तौति।
सः कथयति नद्यजाद्युदात्तत्वे बृहन्मतो रूपसंख्यानं केवलम् एतदेव वार्तिकमत्र उपन्यस्यते। अर्थात नद्यजाद्युदात्तत्वे बृहन्मतो रूपसंख्यानं नदी संज्ञकस्य अत्र अजादित्यस्य यदा ग्रहण उदात्तत्वे बृहत् शब्दस्य महत् शब्दस्य अपि ग्रहणं करणीयं। तेन बृहति बृहता महति महता इत्यस्यापि भवति। अत्र एतद्विषये कैयटः सम्यक् विचारयति। सः कथयति क्षत्रिवद्भावादेव सिद्धत्वात् नियमार्थमेतत्। यद्यपि बृहत् शब्दोऽपि क्षत्रिप्रत्ययान्तः पृङ्गुव्रहेणे इति धातुः एवं मह पूजायाम् इति धातु तस्य महत् इति भवति। क्षत्रिप्रत्यय सति तेन क्षत्रिप्रत्ययन्त्वादेव बृहति बृहता महति महता इत्यत्र स्यात्। अत्र नद्यजादि इति कथनस्य का आवश्यकता वर्तते इति अत्र प्रश्नः भवति। तदा उच्यते क्षत्रिवद्भावादेव सिद्धत्वात् नित्य नियमार्थम एतत् वर्तते। प्रसादिभ्यो मा भूत् पृषत् आदिभ्यो एतत् कार्यं न स्यात्, अन्यथा तत्रापि स्यात्। पृषत् प्रभृतयः अपि शब्दाः क्षत्रप्रत्ययान्ताः वक्तुं शक्यन्ते। पृषदादिभ्यो मा भूत् इत्येव ये तु गौरादिषु बृहन् महत् इति पाठः वर्तते तेन तत्रैव स्यात् सिद्धः। किमर्थम् एतस्य ग्रहणम् इत्यपि शङ्का भवितुमर्हति। तदा उच्यते बृहन्मति इति पठन्ति तेषाम् अनर्थकः असौ पाठः। सः पाठः अनर्थकः, तस्य पाठः न करणीयः। तत्र कथम् अनुसर्जनाधिकाराच्च अतिबृहति अतिमहति इति गौरादि पाठम् आश्रित्येव ङीष प्रत्ययः भवति। तेन अत्र तादृशी नास्ति। गौरादि ङीष नास्ति अत्र, अपितु ङीवेव तत्र उगिल्लक्षणः। अत्र ङी प्रत्ययः एव भवति उगितस्य इति सूत्रेण। तस्य अनेन उदात्तता जायते। प्रश्नः भवति नन्वत्र तदन्त विध्यभावात् न प्राप्नोति, तदत् विधि नास्ति। अतः बृहत् शब्दस्य महत् शब्दस्य ग्रहणं भवितुमर्हति, किन्तु अतिबृहति अतिमहति तस्य ग्रहणं कथं भवितुमर्हति। तदन्त विध्यभावात् इति प्रश्नः जागर्ति। तदा उच्यते नैतदस्ति, एवं नास्ति। तदन्तेऽपि बृहन्महद्भ्यां परे नद्यजाति भवतः। क्षत्रान्तादपि अत्र परः बृहत् शब्दः महती शब्दः एते शब्दे वर्तन्ते। तेन अत्र तया रीत्यैव अत्र कार्यं स्यात्। अत्र न कश्चन दोषः इति सम्यक्तया प्रतिपादितवान् भाष्यकारः कैयटश्च। अतः अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।